प्रसीदं नवनीतचोरं गोपाङ्गनानां चतुर्चोरम् अनेकजन्मार्चितपापचोरं चोराग्रगण्यं पुरुषं नमामि। क्षीराधिकाय हृदयस्य चोरं नामाम्बुजश्यामलाकान्तिचोरं पदाश्रितानां च समस्तचोरं चोराग्रगण्यं अकिञ्चादिकृत्य पदाश्रितः करोति भिक्षुं पतिगेहहीनं येनाज्ञाहो विषयचोरत्रि दृष्टाश्रुतो न जगत्रायते यदीयनामापि हरत्यशेषं गिरिप्रशानं पापरतान् आचार्यरूपो ननुचोरति दृष्ट्वा श्रुतो वा न माया धनं च मानं च सद्वेद्यानि प्राणामग्रहीत्वा मामसमेव पालाह्यतिक्रोधितोऽध्यायचोरा त्वं भक्तिदानासि मायामेव चिन्तासि घोरं जमपाशशूलं